शापात् मुक्तः विरुथः। उग्रतपसिः निलीनस्य ध्रुवस्य तपसः भङ्गार्थम् इन्द्रः विरुथनामकं गन्धर्वं राक्षसरूपेण प्रेषितवान्। तस्य परपीडाप्रवृत्तिं दृष्ट्वा कुपितः कश्चन मुनिः भवान् वस्तुतः अपि राक्षसः भवतु इति शापं दत्तवान्। एवं विरुथः देवत्वात् वञ्चितः भूत्वा राक्षसत्वं प्राप्तवान्। शबरीनदीतीरे वसन् सः दृष्टिगोचरीभूतान् जनान् खादन् दिनानि यापयति स्म। विरुथः राक्षसत्वं प्राप्तवान् चेदपि दिव्यज्ञानात् तु वञ्चितः न आसीत्। अतः त्रिषु लोकेषु यद्यत् प्रचलति स्म तत् सर्वं ज्ञायते स्म तेन। शबरी-गोदावरी-नदीसङ्गमे स्थिते आश्रमे केचन मुनयः वसन्ति स्म। तत्रत्याः केचन मुनिकुमाराः कदाचित् समिधः आनेतुम् अरण्यं गतवन्तः आसन्। तत्समये विरुथः तत्र आगतवान्। तं दृष्ट्वा सर्वे मुनिकुमारकाः भीत्या पलायनं कृतवन्तः। किन्तु भरतः नाम बालकः भीतिम् अप्राप्नुवन् तत्रैव स्थितवान् आसीत्। तस्य धैर्यं दृष्ट्वा विरुथः आश्चर्यं सन्तोषं च अनुभूतवान्। ततः पलायिताः मुनिकुमारकाः आश्रमप्रदेशं गत्वा भरतस्य पितरम् उक्तवन्तः, भवतः पुत्रं राक्षसः गृहीतवान् अस्ति इति। भरतस्य पिता धावन् अरण्यम् आगत्य पुत्रं बन्धितवन्तं विरुथं नमस्कृत्य प्रार्थितवान्, एषः मम एकमात्रपुत्रः, एतं परित्यजतु कृपया इति। अस्तु तर्हि, किन्तु एतदर्थं कश्चन नियमः पालनीयः भवता। श्वः प्रातः अहं पुनः अत्र आगमिष्यामि। तदभ्यन्तरे मया ज्ञातुम् अशक्ये स्थले एषः गोपनीयः भवता। एतत् कर्तुं शक्तं चेत् अहं भवतः पुत्रं न पीडयिष्यामि अहम् इति उक्तवान् विरुथः। भरतम् आश्रमं नीतवान् तदीयः पिता। विशिष्टेन यज्ञेन ब्रह्माणं सन्तोषितवान्। सन्तुष्टः ब्रह्मा तस्य पुरतः प्रत्यक्षः जातः। मम पुत्रः राक्षसस्य दृष्टिगोचरः यथा न स्यात् तथा श्वः प्रातःकालपर्यन्तं रक्षणीयः भवता इति ब्रह्माणं प्रार्थितवान् सः। एतां प्रार्थनाम् अङ्गीकृतवान् ब्रह्मा स्वलोकं गत्वा स्वस्य आसनभूतनस्य कमलस्य दलरूपेण भरतं परिवर्तितवान्। अनन्तरदिने आगतः विरुथः भरतस्य पितरम् उक्तवान्, मूर्ख, ब्रह्मणः आसनभूतस्य कमलस्य दलरूपेण भरतः गोपितः चेत् किं मया न ज्ञायेत? भवतु नाम, अन्यम् अवकाशं ददामि। श्वः प्रातःकालाभ्यन्तरे अन्यत्र गोपयतु पुत्रम् इति। एतत् सन्दर्भे शङ्करं सन्तोष्य पुत्रगोपनार्थं प्रार्थनां कृतवान् भरतपिता। शङ्करः भरतं कैलासं नीत्वा पुष्परूपेण परिवर्त्य पार्वत्याः कर्णे स्थापितवान्। अनन्तरदिने आगतः विरुथः, अद्य भवता कैलासे पार्वत्याः कर्णे पुष्परूपेण पुत्रः गोपितः अस्ति खलु? अस्तु नाम, तृतीयम् अपि अवकाशं ददामि भवते। पुत्रगोपनार्थं प्रयत्नं करोतु भवान् इति उक्त्वा ततः निर्गतवान्। एतस्मिन् दिने भरतपिता महाविष्णुम् आराधितवान्। विष्णुः प्रत्यक्षः अभवत्। ब्रह्मा शङ्करः च यथा प्रार्थितौ आस्तां तथा विष्णुम् अपि प्रार्थितवान् भरतपिता। विष्णुः भरतेन सह
ततः प्रस्थितवान्। अनन्तरदिने विरुथः आगतवान्। दिव्यदृष्ट्या त्रिषु लोकेषु अपि अवलोकितवान् सः, किन्तु कुत्रापि भरतः तेन न दृष्टः। अतः सः उच्चस्वरेण, भोः मुनिपुत्रक, कुत्र अस्ति भवान् इति पृष्टवान्। अत्र अस्मि इति भरतस्य ध्वनिः श्रुतः। भवन्तं न पीडयामि, मत्पुरतः आगच्छतु तावता इति उक्तवान् विरुथः। तत्क्षणे एव विरुथस्य हृदयं विभिद्य बहिः आगतवान् भरतः। राक्षसः प्राणैः वियुक्तः जातः। ततः तस्य शापविमोचनं जातम्। सः गन्धर्वरूपं प्राप्य भरतस्य पितरं नमस्कृत्य स्वर्गं प्रति गतवान्। कथा समाप्ता।